समदामुपस्थे अनाविद्धया तनुवा जयत्वगो सत्वा वर्मणो महिमा पिबत्तु धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्रा समदो जयेम धनुश्शत्रोरपकामङ्कृणोति धन्वना सर्वा प्रदिशो जयेम वक्ष्यन्ति वेदागनीगन्ति कर्णम् प्रियगो सखायम् वरिरस्वजाना योषेवशिङ्देवि तताधिधन्वन्ज्या इयगो समने पारयन्ति ते आचरन्ति रमने वयोषा मातेव पुत्रम् विभृतामुपस्थे अभजत्रून विद्यतागो संविधाने आत्मीमे विस्फुरन्ति अमित्रान् बह्वीनाम् पिता बहुरस्य पुत्रश्चिश्च कृणोति समनावगत्य यजुधिः सङ्गा पृतनाश्च सर्वाः पृष्ठे निनद्धो यदि प्रसूदः रथेरिष्ठम् नयति वाजिनः पुरो यत्र यत्र कामयते सुषारथिः अभीषूनाम् महिमानम् वनाय रमणः पश्चादनुयच्छन्ति रश्मयः तीव्रान् घोषान् कृण्वते वृषपाणयोश्वरथेभिः सह वाजयन्तः अवक्रामम्बः प्रबलैरमित्रान् क्षिणम् विशत्रोरणपव्ययन्तः रथवाहनगोहवेयस्य नाम यत्रायुधम् निहितमस्य वर्म तत्रारथमुपशक्मगोधदेव विश्वाः वयगो मनस्य मानाः स्वादुषगोरः पितरो वयोधाः कृच्छ्रेश्रितः शक्तिवन्दोगभीराः चित्रसेना इषुबला अमृद्धा सतो वीरा उरवो व्रातसाः ब्राह्मणादः पितरः सोम्यादः शिवेनो द्यावा पृथिवी अनेहसा तोषानः पादुदुरिता दुता वृधो रक्षामागिर्णोऽघशनोष ईशत सुपर्णम् वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पदति प्रसूता यत्रा नरः सञ्च विषद्रवन्ति दत्ता स्मभ्यमिषवः शर्मयगोधन् ऋजीते परिवृन्धिनोऽष्मा भवतु नस्तनोः सोमो अधिप्रवीतु नो दिदिः शर्म यच्छतु आजङ्घन्ति सान्वेषान् जघनागुम् उपजिघ्नते अश्वाजनि प्रचेतसोऽश्वान् समत्सु चोदया अहिरिव भोगैः पर्येति बाहुम् याया हेतिम् हरिबाधमानः
Hastagno Vishva Vajunani Vitvan Puman Pumagau Zambaripatul Vishvataha Manaspade Vitvangohi Bhuya Asmatsakha Pradarana Suviraha Gobhi Sannadho Asi Vidayasva Sthatare Jayatu Vitvani Divah Pradhivyah Paryojamudhvitam Vanaspadibhyah Paryahritakam Sahaha Apamojjvanam Varigobhiravutam Indrasya Vajjagoha Visharathayaja Indrasya Vajjro Marutanikam Mitrasya Garbho Varunasya Nabhi Semanno Havyada Rinjushano Devaratha Pradihavya Gupaya Ubashvadaya Pruthivi Udadhyam Purutra Devarutam Nishthitan Jagat Sarundu Petaju Indrena Devair Durat Daviyo Apaseta Shatrune Akramdaya Palamojona Adha Ishtani Durita Vadhamana Apaprothadundu Pedurchunago Ita Indrasya Mushtirasi Lidayasva Amuraja Pratyavartajema Ketumadundu Pirvavadidi Samashvaparnascharam Vinodaro Makamindra Rathiro Jayandu Yovaita Brahmano Veda Amrudena Vritam Purim Tasmayim Brahmaja Brahmaja Ayukkirtim Rajandadu Shriyakkantaya Kalyana Nishaye Nishayirthiyam Shri Venkata Nivasaya Shri Nivasaya Mangalam Priya Kamalekshana
Bye.
Krishna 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 Narajanma bandaga Shri